अखंड संस्कृत वातावरणे आत्मीय संस्कृत बंधुजनानां मध्ये आनंदेन दिनद्वयं यापयामः चेत् अत्यद्भुत अनुभूतिं प्राप्नुयामः खलु। अस्मिन् मासे फेब्रुवरी 22-23 दिनाङ्कद्वये आन्ध्रप्रदेश प्रान्त सम्मेलनं भविष्यति। आन्ध्रप्रदेशस्य सर्वस्थानेभ्यः संस्कृतभारती कार्यकर्तारः आगमिष्यन्ति। सर्वे मिलित्वा महोत्सवरूपेण बहूनि उत्तमानि कार्याणि कुर्वन्ति। उत्साहेन सर्वे बालाः ज्येष्ठाः मिलित्वा गीतानि गायन्तः, निनादानि कुर्वन्तः, शोभायात्रां कुर्वन्ति। संस्कृत विज्ञान वस्तु प्रदर्शिनी तत्र आयोजिता भविष्यति। अत्यन्त उत्तमतया तत्र भागं स्वीकुर्मः वयं। प्रारम्भस्तरतः कोविद पर्यन्तं संस्कृत अध्ययनार्थम् अपेक्षितानां सर्वेषां पुस्तकानां प्रदर्शनं विक्रयणं च भविष्यति। विविध परीक्षासु पञ्जीकरणं तत्रैव सद्यः कर्तुं शक्नुमः। संस्कृत पंडिताः, ज्येष्ठ कार्यकर्तारः संस्कृत कार्यार्थं स्वजीवनं ये अर्पितवन्तः तादृशाः महानुभावाः आगत्य सर्वेषां कृते मार्गदर्शनं करिष्यन्ति। तत्र सर्वत्र अखंड संस्कृत वातावरणं भविष्यति। बाल्यकालतः ये केवलं संस्कृत भाषणं कृतवन्तः तादृशाः संस्कृत मातृभाषी बालाः, तेषां कुटुम्बसभ्याः, संस्कृत अभिमानिनः, संस्कृत शिक्षकाः, संस्कृत छात्राः सर्वे मिलित्वा आत्मीय संस्कृत वातावरणे दिनद्वयं महदानन्देन यापयिष्यन्ति। संस्कृत भोजनं, संस्कृत क्रीडाः, संस्कृत चर्चाः सर्वं संस्कृतमयं भवति। आनन्दसभा इति संस्कृत सांस्कृतिक कार्यक्रम योजना भविष्यति। तत्र नाटकानि, गीतानि, नृत्यानि कृत्वा दृष्ट्वा आनन्दपारवश्यं प्राप्नुयामः। अतः अहं प्रार्थयामि, अवश्यम् आगच्छन्तु। प्रान्तस्य संस्कृत महोत्सवे वयं सर्वे भागं स्वीकुर्मः। मधुर स्मृतयः मिलन्ति, स्वीकृत्य गच्छामः। नूतनोत्साहेन स्वक्षेत्रं गत्वा पुनः संस्कृत कार्यम् अत्यन्त उत्तमतया करिष्यामः। सर्वेभ्यः हार्दिक स्वागतम्।